अथ श्री विष्णु सहस्रनाम स्तोत्रम् अस्य श्री विष्णुर्सहस्रनाम स्तोत्र महामन्त्रस्य श्री भगवान् वेदव्यास ऋषिः अनुष्टुप् छन्दः श्री महाविष्णुर्देवता ध्यानं तन्दाकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। ॐ नमो भगवते वासुदेवाय। ॐ नमो नारायणाय। ॐ विश्वस्मै नमः। ॐ विश्वं विष्णोर्वषडकारो भूतभव्य भवत्प्रभुः भूतकृद्भुतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अवयः पुरुषो साक्षी क्षत्रज्ञोऽक्षर एव च योगयोगविदां नेता प्रधान पुरुषेश्वरः नारसिंह वपुः श्रीमान् केशवः पुरुषोत्तमः सर्वशिवस्थानोर्भूतानिर्धिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभूशम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनि धनो धाता विधाता धातुरुत्तमः अप्रमेय ऋषिकेशः पद्मनाभोऽमरप्रभुः विश्वकर्मा मनुस्त्वष्टा स्तविष्ठस्तविरो ध्रुवः अग्राह्यः शाश्वतः कृष्णो लोहिताख्यः प्रदर्दनः प्रभुतस्त्रीककुब्धाम पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठश्रेष्ठः प्रजापतिः हिरण्यगर्भभूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान् सुरेशः शरणं शर्म विश्वरेतः प्रजाभवः अह संवत्सरो व्याळः प्रतयः सर्वदर्शनः अज सर्वेश्वर सिद्धा सिद्धि सर्वादिराच्युतः वृषा कपिरामय्यत्मा सर्वयोग विनिश्रुतः वसुर्वसो मना सत्य समाता संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रबहुशिरा बभ्रुर्विश्वयोनि शुचिस्रवाः अमृतस्सा सदस्तानुर्वरारोहो महातपाः सर्वगः सर्वविद्वानुर्विश्वकसेनो जनार्दनः वेदो वेदविदो व्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षसुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहः चतुर्नष्ट्रः चतुर्भुजः भ्राजिष्णुर्भोजनं भुक्ता सहिष्णुर्जगदादिजः अनघो विजयजेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशोरमोघः सुचिरुर्जितः अतीन्द्रसङ्ग्रह सर्गो धृतात्मा नियमो यमः वेद्य वेद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महस्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्दस्य वपो श्रीमान् मे आत्मा महादृधृक् महिश्वासो मयि भर्ता श्रीनिवास सतां गतिः अनिरुद्धसुरानन्दो गोविन्द गोविदाम्पतिः मरीचिर्दमनो हंसो सुपर्णो भुजगोत्तमः हिरण्यनाभसुतवः पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धिमान् स्थिरः अजो धर्मर्षणशास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुतमो धाम सत्यसत्यपराक्रमः निमिषो निमिषसाग्रीवाचस्पतिरुदारधीः अग्रणिग्रामणि श्रीमान्यायनेता समीरणः सहस्रमूर्ध विश्वात्मा सहस्राख्य सहस्रपात् अवर्तनो निवृतात्मा संवृता संप्रमर्दनः अह संवर्तको बह्निरनिलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वधृग् विश्वभुग् विभुः
सत्कर्ता सत्कृत साधुर्जह्नुर्नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्टशिष्टकृच्छुचिः सिद्धार्थसिद्धसङ्कल्पा सिद्धिदा सिद्धिसाधनः वृषाही वृषभो विष्णु वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपा बृहद्रूपा शिविष्टः प्रकाशनः ओजस्तेजो दिदधरः प्रकाशात्मा प्रतापनः रुद्रस्पष्टाक्षरो मन्द्रः चन्द्रं सुरभास्करद्युतिः अमृतांशुद्भवो भानु शशबिन्दु सुरेश्वरः औषधं जगतः सेतु सत्यधर्मा पराक्रमः भूतभव्यभवनाथः पवनः पावनो नलः कामः कामकृत्कान्तः कामकामप्रदः प्रभुः युगादिकृद्युगावर्तो नैकमायो महासनः अदृश्य व्यक्तरूपस्य सहस्रजितनन्तजित् इष्टो विशिष्टशिष्टेष्ठ शिखण्डी नाहुषा वृषः क्रोधः कृत्कर्ता विश्वर्बाहुर्महीधरः अच्युतः प्रतितः प्राणः प्राणदो वासवानुजः अपाङ्निधिरधिष्ठानम् अप्रमता प्रतिष्ठितः स्कन्दधर धुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकस्तारणस्तारः शूरशौर्यर्जनेश्वरः अनुकूलः सदावर्ती पद्मी पद्मनिभीक्षणः पद्मनाभोरविन्दाक्षः पद्मगर्भः शरीरभृत् महर्द्युरुर्ध्ववृद्धात्मा महक्ष गरुडध्वजः अतुलः सर्वभीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः वीक्षररोहितो मार्गो हेतुर्दामोदरः सहः महीधरो महाभागो वेगवानमितासनः उद्भवोक्षभणो देवः श्रीगर्भः परमेश्वरः कारणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थान संस्थान स्थानदो ध्रुवः परर्धि परमास्पष्ट स्तुष्टपुष्ट शुभेक्षणः रामो विराम विरजो मार्गनेयो नयो नयः वीरशक्तिमतां श्रेष्ठो धर्मो धर्म विदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवपृतुः हिरण्यगर्भः शत्रुघ्नो व्याप्तवायुरदक्षदः ऋतुः सुदर्शनः कालः परमेष्टि परिग्रहः उग्रसंवत्सरो दक्ष विश्रामो विश्वदक्षिणः विस्तारस्थावरस्थानं प्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्वीणस्तविष्टभुर्धर्मयूपो महामखः नक्षत्रनेमि नक्षत्री क्षमक्षाम समीहनः यज्ञयज्ञमहेजश्च क्रतुसत्रं सताङ्गतिः सर्वदर्शे विमुक्तात्मा सर्वज्ञ ज्ञानमुत्तमम् सुब्रता सुमुखा सूक्ष्मा सुघासो सुखदा सुहृत् मनोहरो जितक्रोधो वीरर्बाहुर्विदारणः स्वापन स्ववस व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मगुप्धर्मकृद्धर्मी सदसक्षरमक्षरम् अविज्ञातसहस्रं सुरविधाता कृतलक्षणः गभस्तिनेमि सत्त्वस्थः सिंहभूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गुप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भक्ता कपीन्द्रो भूरि दक्षिणः सोमपामृतपः सोम पुरुजित् पुरुषोत्तमः विनयजय सत्यसन्धो दासार्ह सात्वतं पतिः जीव विनयिता साखी मुकुन्द मितविक्रमः अम्भो निधिरनन्तात्मा महोदधिशयोन्दकः अजो महारसोभाव्यो जितामित्रः प्रमोदनः आनन्दो नन्दन नन्द सत्यधर्मा त्रिविक्रमः महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्ष महाशृङ्गकृतान्धकृत् महावराह गोविन्द सुसेनः कनकाङ्गदी गुह्यो गभीर गहनो गुप्तशक्रगदाधरः
वेदसङ्गजितः कृष्ण दृढसङ्कर्षणाच्युतः वरुणो वारुणो वृक्ष पुष्कराक्ष महामनः भगवान् भगहानन्दी वनमाळी हलायुधः आदित्यो ज्योतिरादित्य सहिष्णुर्गतिसत्तमः सुधन्वाखण्ड परशुर्दारुणो द्रविणप्रदः दिवि स्फुरुक् सर्वदृग्व्यासो वाचस्पतिरयो निजः त्रिसामासामग साम निर्वाणं भेषजं भिषक संन्यासकृत्सम शान्तो निष्ठा शान्तिः परायणं शुभाङ्ग शान्तिद स्रष्टा कुमुदः कुवलेशयः गोहित गोपतिर्गुप्ता वृषभाक्ष वृषप्रियः अनिवर्ति निवृतात्मा संक्षेप्ता खेमकृच्छिवः श्रीवत्सवक्य श्रीवास श्रीपति श्रीमताम्बरः श्रीदश्रीश श्रीनिवास श्रीनिधि श्रीविभावनः श्रीधर श्रीकर श्रेय श्रीमल्लोकात्रयाश्रयः सख्य संग सदानंद नंदिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्चिन्न संशयः उदीर्ण सर्वतस्ताख्युरनिश शाश्वत स्थिरः भूषयो भूषण भूतिर्विशोक शोकनाशनः अर्चिष्मानर्चित कुम्भो विशोधात्मा विशोधनः अनिरुद्धो प्रतिरतः प्रद्युम्नोऽमित विक्रमः कालनेमिनिहा वीरः शौरिशूरे जनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिया हरिः कामदेवः कामपाल कान्ति कामकृतागमः अनिर्देश्य वपुर्विष्णुर्वीरो नन्दो धनञ्जयः ब्रह्मण्यो ब्रह्मकृत् ब्रह्मा ब्रह्म ब्रह्म विवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाकर्मो महाकर्मा महतेजा मुहुरगः महाकर्तर्महायज्वा महायज्ञो महाभिः स्तव्यस्तव प्रियः स्तोत्रं स्तुतिस्तोतरणप्रियः पूर्णः पुरयिता पुण्य पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो वसुरेता वसप्रदः वसप्रदो वासुदेव वसर्वसुमनाभिः सद्गति सत्कृति सत्ता सद्भूति सत्परायणः सूरसेनो यदो सृष्टा सन्निवास सुयामुनः भूतवासो वासुदेव सर्वासुनिलयो नलः दर्पः दर्पदो दृक्तो दुर्धरो था पराजितः विश्वमूर्ति महामूर्ति दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्ता शतमूर्ति शताननः एको नैकसवः किं यतत्पदो मनोतमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्ण हेमाङ्गो वरङ्गस्सन्दनागति वीरः विषमशून्य घृताशीरचलः अमानी मानदो मान्य लोकस्वामी त्रिलोकधृक् सुमेधा मेधजो धन्य सत्यमेधा धराधरः तेजो वृषोदितधर सर्वशस्त्रमृताम्बरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गगदाग्रजः चतुर्मूर्तिः चतुर्बाहुः चतुर्व्यूहः चतुर्गतिः चतुरात्मा चतुर्भावः चतुर्वेदविदेकपात् समावर्तो निवृतात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्ग दुरावास दुरारिः शुभाङ्गलोकसारङ्ग सुतन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भव सुन्दरो सुन्दरत्ननाभ सुलोचनः अर्कवाजसन शृङ्गी जयन्त सर्वविजयी सुवर्णबिन्दुरक्षभ्यः सर्वभागीश्वरेश्वरः महारथो महागर्तो महाभूत महारिधिः कुमुदः कुन्दरः कुन्द पर्जन्यः पावनो नीलः अमृतासोऽमृतवपुः सर्वज्ञो सर्वतोमुखः सुलभ सुब्रत सिद्ध शत्रुजिच्छत्रुतापनः न्यग्रधो दुम्बुर अश्वश्चाणुरान्ध्रनिशोधनः सहस्रार्चे सप्तजिह्व सप्तैधा सप्तवाहनः अमूर्तिरनघो चिन्तो भयकृद्भयनाशनः अणुर्बृहत्कुशस्थूल गुणभुर्निर्गुणो महान् अधृत स्वाधृत स्वास्य प्राग्वंशो वंशवर्धनः भारभृत्कथितो योगी योगी स सर्वकामदः आश्रम श्रवण क्षाम सुपर्णो वायुवाहनः
धनुर्धरो धनुर्वेदो दण्डदमयिता दमः अपराजिता सर्वसः नियन्ता नियमो यमः तत्त्ववान् सात्विका सत्य सत्यधर्मापरायणः अभिप्राय प्रियारोरः प्रियकृत्प्रीतिवर्धनः व्यासगते ज्योतिषुरुचिरुतभग्विभुः रविर्विरसोन सूर्य सवितारविलोचनः अनन्तहुतभुद्भक्ता सुखदो नैकजोऽग्रजः अनिर्वीण सदामर्षि लोकाधिष्ठानमद्भुतः सनातनतमः कपिल कपिरपयः स्वस्ति दा स्वस्ति कृ स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः औरद्रः कुण्डली चक्री विक्रम्युर्जितशासनः शब्दादिगा शब्दसः शिशिरा सर्वरीकरः अक्रूरपेशलो दक्ष दक्षिणाङ्ख्यविणाम्बरः विद्वतमो वीतभया पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यदुःस्वप्ननाशनः वीरः रक्षणसन्तो जीवनः पर्यवस्थितः अनन्तरूपनन्तशिर्जितमन्युर्भयापहः ततोरस्रोगभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भुवो लक्ष्मी सुवीरो रुचिराङ्गदः जननो जनजन्मादिर्भीम भीम पराक्रमः आधार नीलयोधासा पुष्पः सप्रजागरः ऊर्ध्वसत्पथासारः प्राणदः प्रणव प्रणः प्रमाणं प्राणनिलय प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरादिगः भूर्भुवः स्वस्तरुस्तारा सपिता प्रपितामहः यज्ञ यज्ञपतिर्यज्वा यज्ञज्ञो यज्ञवाहनः यज्ञभृत् यज्ञकृत् यज्ञ यज्ञभोग्यज्ञसाधनः यज्ञादकृद्यज्ञगुह्यमन्नमन्नादयेव च आत्मयोनिशयञ्जातो वैख्यानसमगायनः देवकीनन्दनः स्रष्टा कितिस्सपापनाशनः शङ्खभुर्नन्दकी चक्रे सर्गधन्वागदाधरः रथाङ्गपाणिरक्षाभ्यः सर्वप्रहरणायुधः ॐ सर्वप्रहरणायुधः ॐ नमैते श्रीराम राम रामेति मनोरामे मनोरमे सहस्रनाम तत्तुल्यं रामनामं वरानने ॐ विसर्गबिन्दुमात्राणि पदपादक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व परमेश्वर अपराधसहस्राणि क्रियते हर्निशङ्मया तानि सर्वाणि मे देव क्षमस्व पुरुषोत्तम ॐ शान्ति शान्ति शान्तिः।